अथ जनमङ्गलस्तोत्रम् हरिः ॐ नमो नमः श्री हरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्यैर्विविधैरुपहारकैः सम्पूजिताय भक्तौघैः सिताम्बरधराय च नाम्नामष्टोत्तरशतम् चतुर्वर्गमभीप्सताम् सद्यः फलप्रदम् नृणाम् तस्य वक्ष्यामि सत्पतेः अस्य श्रीजनमङ्गलाख्यस्य श्रीहरयष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य शतानन्दऋषिः अनुष्टुप् छन्दः धर्मनन्दन श्रीहरिर्देवता धार्मिक इति बीजम् बृहद्वदधर इति शक्तिः भक्तिनन्दन इति कीलकम् चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानम् वर्णिवेश रमणीय दर्शनम् मन्दहास रुचिराननाम्बुजम् पूजितम् सुरनरोत्तमेर्मुदा धर्मनन्दनमहम् विचिन्तये श्रीकृष्ण श्रीवासुदेवो नरनारायण प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधर शुद्धो राधा कृष्णेश्च दैवतः मरुत्सुत प्रियः काले भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः क्षमानिधिः सदोर्निद्रो ज्ञाननिष्ठस्तः प्रियः सिद्धेश्वर स्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महारथः साधुशीलः साधुविप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणस्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलदिट्फलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसंकोचको Okay.